ಓಂ ಸದಾಶಿವಸಮಾರಂಭಾಂ ಶಂಕರಾಚಾರ್ಯಮಧ್ಯಮಾಂ ಅಸ್ಮದಾಚಾರ್ಯಪರ್ಯಂತಾಂ ವಂದೇ ಗುರುಪರಂಪರಾಂ ಖಾನಿಲಾಗ್ನ್ಯಬ್ಧರಿತ್ರ್ಯಂತಂ ಸ್ರಕ್ಫಣೀವೋದ್ಗತಂ ಯತಃ ಧ್ವಾಂತಚ್ಛಿದೇ ನಮಸ್ತಸ್ಮೈ ಹರಯೇ ಬುದ್ಧಿಸಾಕ್ಷಿಣೇ ಅಲಬ್ಧ್ವಾತಿಶಯಂ ಯಸ್ಮಾದ್ವ್ಯಾವೃತ್ತಾಸ್ತಮಬಾಧಯಃ ಗರೀಯಸೇ ನಮಸ್ತಸ್ಮಾ ಅವಿದ್ಯಾಗ್ರಂಥಿಭೇದಿನೇ. ಷಟ್ತ್ರಿಂಶತ್ತಮಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಸಂಬಂಧಃ ನನು ಆತ್ಮಜ್ಞಾನಂ ಅಪಿ ಅವಿದ್ಯೋಪಾದಾನಂ ನಹಿ ಶಾಸ್ತ್ರಶಿಷ್ಯಾಚಾರ್ಯಾದಿ ಅನುಪಾದಾಯ ಆತ್ಮಜ್ಞಾನಂ ಆತ್ಮಾನಂ ಲಭತೆ ಇತಿ ನೈಷ ದೋಷಃ. ಯತಃ ಆತ್ಮಜ್ಞಾನಂ ಹಿ ಸ್ವತಃ ಸಿದ್ಧ ಪರಮಾರ್ಥಾತ್ಮವಸ್ತು ಸ್ವರೂಪಮಾತ್ರಾಶ್ರಯಾದೇವ ಅವಿದ್ಯಾ ತದುತ್ಪನ್ನ ಕಾರಕಗ್ರಾಮ ಪ್ರಧ್ವಂಸಿ ಸ್ವಾತ್ಮೋತ್ಪತ್ತಾವೇವ ಶಾಸ್ತ್ರಾದ್ಯಪೇಕ್ಷತೆ ನೋತ್ಪನ್ನಂ ಅವಿದ್ಯಾನಿವೃತ್ತೌ ಕರ್ಮ ಪುನಃ ಸ್ವಾತ್ಮೋತ್ಪತ್ತೌ ಉತ್ಪನ್ನಂಚ ನಹಿ ಕ್ರಿಯಾಕಾರಕನಿಸ್ಪೃಹ ಕಲ್ಪಕೋಟಿವ್ಯವಹಿತಫಲದಾನಾಯ ಸ್ವಾತ್ಮಾನಂ ಬಿಭರ್ತಿ ಸಾಧ್ಯಮಾನಮಾತ್ರರೂಪತ್ವಾತ್ ತಸ್ಯಾಹ ನ ಚ ಕ್ರಿಯಾ ಆತ್ಮಜ್ಞಾನವತ್ ಸ್ವಾತ್ಮಪ್ರತಿಲಂಭಕಾಲೇ ಏವ ಸ್ವರ್ಗಾದಿಫಲೇನ ಕರ್ತಾರಂ ಸಂಬಧ್ನಾತಿ. ಆತ್ಮಜ್ಞಾನಂ ಪುನಃ ಪುರುಷಾರ್ಥಸಿದ್ಧೌ ನೋತ್ಪದ್ಯಮಾನ ಸ್ವರೂಪವ್ಯತಿರೇಕೇಣ ಅನ್ಯತ್ ರೂಪಾಂತರಂ ಸಾಧನಾಂತರಂ ವಾ ಅಪೇಕ್ಷತೆ. ಕುತ ಏತತ್ ಯತಃ ಬಲವದ್ಧಿ ಪ್ರಮಾಣೋತ್ಥಂ ಸಮ್ಯಜ್ಞಾನಂ ನ ಬಾಧ್ಯತೆ ಆಕಾಂಕ್ಷತೆ ನ ಚಾಪ್ಯನ್ಯದ್ ಬಾಧನಂ ಪ್ರತಿ ಸಾಧನಂ ಇತಿ. ಇದಾनीं ವ್ಯಾಖ್ಯಾನೇನ ಸಹ ಇದಂ ವಿಚಾರ್ಯತೆ. ವ್ಯಾಖ್ಯಾನಂ ಅಜ್ಞಾನೋತ್ಥತ್ವಾಚ್ಚೇತ್ ಕರ್ಮಣಾಂ ಅವಿದ್ಯಾನಿವೃತ್ತೌ ಅಹೇತುತ್ವಂ ತರ್ಹಿ ವಿದ್ಯಾಯಾ ಅಪಿ ತದುತ್ಥತ್ವಾವಿಶೇಷಾತ್ ತನ್ನಿವರ್ತಕತ್ವಂ ನ ಸ್ಯಾದಿತಿ ಶಂಕತೆ. ಪೂರ್ವಂ ಪಂಚತ್ರಿಂಶತ್ತಮೇ ಶ್ಲೋಕೆ ಕರ್ಮ ಅಜ್ಞಾನನಿವರ್ತಕಂ ಕುತೋ ನ ಭವತಿ ಇತ್ಯತ್ರ ಕಶ್ಚನ ಹೇತುರುಕ್ತಃ. ಕರ್ಮಾಜ್ಞಾನಸಮುತ್ಥತ್ವಾನ್ನಾಲಂ ಮೋಹಾಪನುತ್ತಯೇ ಇತಿ. ಕರ್ಮ ಅಜ್ಞಾನಸಮುತ್ಥಂ ಭವತಿ, ಅಜ್ಞಾನಜನಿತಂ ಭವತಿ. ತಸ್ಮಾತ್ ತಾದೃಶಂ ಕರ್ಮ ಅಜ್ಞಾನನಿವೃತ್ತಯೇ ನ ಪ್ರಭವತಿ ಇತ್ಯೇತತ್ ಪೂರ್ವಸ್ಮಿನ್ ಶ್ಲೋಕೆ ಉಕ್ತಮಾಸೀತ್. ತತ್ರೇದಂ ಚೋದ್ಯಂ ಯದಿ ಅಜ್ಞಾನೋತ್ಥತ್ವಾತ್ ಕರ್ಮ ಅವಿದ್ಯಾನಿವೃತ್ತೌ ಹೇತುತ್ವಂ ನ ಪ್ರಾಪ್ನೋತಿ ಏವಂ ಸತಿ ಸ ಏವ ಹೇತುಃ ವಿದ್ಯಾಯಾಮಪಿ ಸ ಏವ ಹೇತುರ್ವರ್ತತೆ. ಯೇನ ಹೇತುನಾ ಕರ್ಮ ಅಜ್ಞಾನನಿವೃತ್ತಿ ಸಾಧನಂ ನ ಭವತಿ ತೇನೈವ ಹೇತುನಾ ವಿದ್ಯಾ ಅಪಿ
अज्ञाननिवृत्तिसाधनं न स्यात्। कुतः? तदेव स एव हेतुः विद्यायामपि वर्तते। यः हेतुः कर्मणि उक्तः स एव हेतुः विद्यायामपि वर्तते। कः सः हेतुः इत्युक्ते अज्ञानसमुत्थत्वम्। यथा कर्म अज्ञानसमुत्थं तथा विद्या अपि अज्ञानसमुत्थमेव। कर्म अज्ञानसमुत्थम् इति कथमुच्यते इति चेत् कर्म कारकापेक्षं भवति, कारकं द्वैतनिष्ठं भवति। तस्मात् अज्ञानेन जनितं यद्द्वैतं वर्तते तस्मिन्नेव कर्म उदेति। तस्मात् कर्म अज्ञानसमुत्थम् इत्येतदुच्यते। वस्तुतः अत्र पूर्वस्मिन् श्लोके अज्ञानसमुत्थम् इत्यनेन किमवगन्तव्यम् इत्युक्ते प्रमाणोत्थं न भवति इति। कर्म प्रमाणोत्थं नास्ति इत्येव सिद्धान्तिनः आशयः। यत् प्रमाणोत्थं न भवति, यत् प्रमाणजन्यं न भवति तत् अविद्यां न निवर्तयति इत्येव सिद्धान्तिनः आशयः। किन्तु पूर्वपक्षी मन्यते अविद्यासमुत्थम् इत्युक्ते द्वैतम् आश्रित्य समुत्थितम् इति अभिप्रायः इति मत्वा पूर्वपक्षी चोदयति। यथा कर्म अविद्यासमुत्थं भवति इत्युक्ते अविद्याकृतं यद्द्वैतं तदेव कर्मणः आश्रयो भवति। तस्मात् कर्म अविद्यासमुत्थम्। तथैव विद्या अपि अविद्यासमुत्था भवति। कथम् इत्युक्ते विद्या कदा उदेति? यदा शास्त्ररूपं प्रमाणं वर्तते, कश्चन श्रोता वर्तते, कश्चन शिष्यः, शिष्याचार्यादिभेदजातं यदा वर्तते तदा एव विद्या उदेति। इत्युक्ते विद्या अपि शिष्याचार्यादिभेदेन समुत्थिता भवति, शिष्याचार्यादिभेदात् समुत्था भवति। एवं कृत्वा विद्या अपि अज्ञानहेतुका भवति। तस्मात् अज्ञानसमुत्थत्वं कर्मणः विद्यायाश्च सामान्यम् इति मत्वा पूर्वपक्षी चोदयति। अज्ञानोत्थत्वाच्चेत् कर्मणाम् अविद्यानिवृत्तौ अहेतुत्वम्। तर्हि विद्याया अपि तदुत्थत्वाविशेषात् यथा कर्म अज्ञानसमुत्थं तथैव विद्यायाः अपि अज्ञानसमुत्थत्वं वर्तते इति कृत्वा विद्या अपि तन्निवर्तकत्वं विद्यायाः अपि न स्यात्। विद्या अपि अविद्यानिवर्तिका न स्यात्। इति शङ्कते। ननु इति
मूले ननु आत्मज्ञानम् अपि अविद्योपादानम् आत्मज्ञानम् अपि अविद्यासमुत्थं भवति आत्मज्ञानम् अपि अविद्यासमुत्थं भवति। व्याख्यानं कुतः एतत् आत्मज्ञानम् अपि अविद्यासमुत्थम् इति कथमुच्यते इत्यत आह तत्र हेतुः उच्यते आत्मज्ञानस्य अविद्यासमुत्थत्वे हेतुरुच्यते न हि शास्त्रशिष्याचार्यादि अनुपादाय आत्मज्ञानम् आत्मानं लभते। आत्मज्ञानं कदा आत्मानं लभते? आत्मानं लभते इत्युक्ते उत्पद्यते इत्यर्थः। स्वात्मलाभः इत्युक्ते उत्पत्तिः। आत्मज्ञानं कदा उत्पद्यते? कथम् उत्पद्यते? शास्त्रशिष्याचार्यादि उपादाय आत्मज्ञानम् उत्पद्यते। स्वोत्पत्तौ आत्मज्ञानं शास्त्रशिष्याचार्यादिकं द्वैतम् अपेक्षते। शास्त्रादि अनुपादाय इत्युक्ते विना शास्त्रादीनि आत्मज्ञानं न उत्पद्यते। यदि शास्त्रादयः न सन्ति तर्हि आत्मज्ञानं न उत्पद्यते। तस्मात् आत्मज्ञानम् अपि स्वोत्पत्तौ द्वैतम् अपेक्षते। द्वैतं पुनः अविद्याकृतम् इति कृत्वा अविद्या अपि स्वोत्पत्तौ न आत्मज्ञानम् अपि स्वोत्पत्तौ अविद्याम् अपेक्षते इति एवं प्रश्नः। तत्र उत्तरं व्याख्याने उत्तरं प्रस्तूयते। अविद्याकार्यत्वाविशेषे अपि परमार्थवस्त्वालम्बनतया विषयतो विरोधात् अविद्यानिवर्तकत्वं न विरुध्यते इति परिहरति। इदानीमुच्यते अविद्याकार्यत्व अविशेषे अपि एवं उभयोः अविद्याकार्यत्वम् अविशिष्टं भवति। विद्या अपि अविद्याकार्या एव भवति। तथापि कर्मणः विद्यायाः वैलक्षण्यं वर्तते। कीदृशं वैलक्षण्यं? विद्या विषयतः अपि अविद्याविरोधी भवति। विद्या विषयतः अविद्याविरोधी भवति। एतदिदानीं प्रदर्श्यते। परमार्थवस्त्वालम्बनतया आत्मज्ञानं परमार्थवस्त्वालम्बनं भवति। इत्युक्ते परमार्थं वस्तु आत्मज्ञानस्य विषयो भवति। आत्मज्ञानस्य विषयः कः? परमार्थवस्तु ब्रह्म परमात्मा। तस्मात् विषयतः विरोधात् विद्यायाः अविद्यायाश्च विषयतः विरोधो वर्तते। तस्मात् अविद्यानिवर्तकत्वं न विरुध्यते। विद्यायाः अविद्यानिवर्तकत्वं न विरुध्यते इति परिहरति।
एवं परिहारः नैषदोषः इति। मूले नैषदोषः अयं दोषो नास्ति। कुतः? यतः आत्मज्ञानं हि स्वतःसिद्ध परमार्थात्मवस्तु स्वरूपमात्राश्रयादेव अविद्या तदुत्पन्न कारकग्राम प्रध्वंसी स्वात्मोत्पत्तौ एव शास्त्राद्यपेक्षते। न उत्पन्नम अविद्यानिवृत्तौ। यतः कुतः दोषो नास्ति? यतः यस्मात् आत्मज्ञानं तस्य विषयः कः इत्येतदुच्यते स्वतःसिद्ध परमात्मात्मवस्तु स्वरूपमात्राश्रयात्। स्वतःसिद्धं यत् परमात्मवस्तु यत् परमार्थ क्षम्यतां स्वतःसिद्धः यः परमार्थात्म सम्यक् स्वतःसिद्धं यत् परमार्थात्मवस्तु तस्य स्वरूपमात्रम् आत्मज्ञानस्य आश्रयो भवति। अत्र आश्रयपदेन विषयः विवक्षितः। स्वतःसिद्धः आत्मा एव आत्मज्ञानस्य विषयो भवति। एवं विषयतः विरोधो वर्तते। तस्मात् अविद्या तदुत्पन्न कारकग्राम प्रध्वंसी। आत्मज्ञानम् अविद्यायाः प्रध्वंसी भवति। अपि च तदुत्पन्नं यत् कारकग्रामं तदुत्पन्नः यः कारकग्रामो वर्तते कारकसमुदायो वर्तते तस्यापि प्रध्वंसी भवति आत्मज्ञानम्। तस्मात् विषयतः विरोधः। अपि च अन्यद्वैलक्षण्यं कर्मणः विद्यायाः अन्यद्वैलक्षण्यमप्युच्यते। कर्म स्व उत्पत्तौ अविद्यामपेक्षते। न केवलं स्व उत्पत्तौ अविद्यामपेक्षते अपि तु उत्पत्तेरनन्तरं फलदानाय अपि कर्म अविद्यामपेक्षते। किन्तु विद्या तथा न, आत्मज्ञानं तथा न भवति। आत्मज्ञानम् उत्पत्तौ एव अविद्यामपेक्षते, न तु उत्पत्तेरनन्तरम्। उत्पत्तेरूर्ध्वं फलप्रदाने आत्मज्ञानं कर्म नापेक्षते, न अविद्यां नापेक्षते इति अपरं वैलक्षण्यं कर्मणः आत्मज्ञानस्य च। तदेवोच्यते स्वात्मोत्पत्तौ एव शास्त्राद्यपेक्षते। आत्मज्ञानं स्वात्मोत्पत्तौ एव शास्त्रादिद्वैतम् अविद्याकार्यम् अपेक्षते। न उत्पन्नम् अविद्यानिवृत्तौ। उत्पन्नं सत् उत्पत्त्यनन्तरम् आत्मज्ञानं शास्त्रादि न अपेक्षते। शास्त्रादि निरपेक्षम् एव आत्मज्ञानम् अविद्यां निवर्तयति। कर्म पुनः स्वात्मोत्पत्तौ उत्पन्नं च पुनः इति वैलक्षण्ये। तद्वैलक्षण्येन कर्म स्वात्मोत्पत्तौ
अविद्यामपेक्षते अपि च उत्पन्नं च फलदानाय अविद्यामपेक्षते। अविद्यामपेक्षते इत्युक्ते अविद्याकृतं कारकादिकम् अपेक्षते इत्यभिप्रायः। न तु स्वातन्त्र्येण कर्म स्थातुमर्हति अपि च न स्वातन्त्र्येण फलं प्रदातुमप्यर्हति कर्म। व्याख्यानं तत्र अजडसत्यात्मविषयतया जडानृतानात्मविद्या रूप अविद्या विरोधितामाह। तत्र आदौ अजड सत्यात्मविषयतया आत्मज्ञानस्य विषयः अजडो भवति। अजडः आत्मा इत्युक्ते चैतन्यस्वरूपः आत्मा, अपि च सत्यः आत्मा। तद्वैलक्षण्येन अविद्या अजड न अविद्या जडरूपा भवति। जड अनृत अविद्या जडा भवति, अनृता च भवति, मिथ्या अपि भवति। अपि च अविद्या अनात्मरूपा अपि भवति। तादृशी या अविद्या वर्तते अत्र जडानृत अनात्म विद्यारूपा विद्या विरोधिता। कः पाठः अन्यत्र? जडानृतानात्म विषय जड़ अनृत अनात्म विषय जडानृतानात्म विद्या इत्यस्ति। तत्र जड़ अनृत अनात्म विषय रूपा विद्या इति पाठः साधीयान् इति भाति। एवं अविद्यायाः विषयतः विरोधो वर्तते। ताम् आह विरोधिताम् आह स्वतः सिद्ध परमार्थेति। स्वतः सिद्ध परमार्थ आत्मवस्तु स्वरूपमात्र इति विषयः उच्यते। आत्मज्ञानस्य विषयः उच्यते। अयं विषयः अविद्याविरोधी भवति। विषयतः अविद्यायाः अस्य विरोधो वर्तते। व्याख्यानम् आत्मना परस्परभेदेन ब्रह्मणो भेदेन च विद्याविषयत्वे द्वैतविरोधाभावम् आशंक्य आह। आत्मनां परस्परभेदेन, इदानीं पूर्वपक्षी पृच्छति आत्मनां परस्परभेदेन। पूर्वपक्षी एवं मन्यते आत्मविद्या अपि आत्मानः परस्परभेदेन प्रकाशयति। अपि च जीवस्य ब्रह्मणः अपि
भेदमेव आत्मविद्या विषयीकरोति इति मत्वा पूर्वपक्षी एवं पृच्छति। आत्मनां परस्परभेदेन इत्युक्ते जीवात्मनां परस्परभेदेन ब्रह्मणो भेदेन च आत्मानः परस्परं भिन्नाः, आत्मानः ब्रह्मणः अपि भिन्नाः। एवं विद्याविषयत्वे यदि एवं आत्मानः विद्याविषयाः भवन्ति तर्हि द्वैतविरोधाभावो वर्तते। तत्र द्वैतविरोधो नास्ति। इत्युक्ते विद्या अपि ज्ञानम् अपि द्वैतमेव प्रकाशयति इत्यभिप्रेत्य विद्याविरोधो नास्ति, अविद्याविरोधो नास्ति इति शङ्कते। तस्य समाधानत्वेन तत्र वस्तुस्वरूप इति विशेषणं, वस्तुस्वरूपमात्राश्रयात् इति विशेषणम्। अत्र एकमेव वस्तु प्रकाश्यते इति। भेदेन आत्मानः न प्रकाश्यन्ते, किन्तु एकमेव वस्तुस्वरूपं प्रकाश्यते। व्याख्यानं विभ्रमे अपि अधिष्ठानस्य सामान्येन स्फुरणात्, विभ्रमे अपि भ्रान्तौ अपि अधिष्ठानं सामान्येन स्फुरति। यथा रज्जुसर्पविभ्रमे अपि रज्जुतत्त्वं सामान्येन स्फुरति, इदन्तया स्फुरति। तथैव इदानीम् अज्ञानकाले अपि आत्मतत्त्वं स्फुरति। आत्मतत्त्वस्य स्फुरणम् इदानीमपि वर्तते। एवं सति इदानीं यज्ञानं भवति अस्माकं घटादीनां ज्ञानम् अथवा अहम् इति यत् ज्ञानं भवति, एतस्य आत्मविद्यायाः च को भेदः इति प्रश्नः स्यात्। इदानीं यदस्माकं ज्ञानं भवति अहं मनुष्यः इत्यादिकं, तस्य आत्मविद्यायाश्च को भेदः इति पृच्छते चेत् तस्य उत्तरत्वेन तत्र मात्रपदं वर्तते। स्वरूपमात्राश्रयात् इति। इदानीम् आत्मनः स्वरूपं स्फुरति, किन्तु तेन सह अध्यस्तानि रूपाणि अपि स्फुरन्ति। किन्तु आत्मविद्यायां किं स्फुरति? आत्मस्वरूपमात्रं स्फुरति। तत्र आत्मस्वरूपव्यतिरिक्तं किमपि न स्फुरति, एकमेव आत्मवस्तु स्फुरति इति विद्यायाः विशेषः, विद्यायाः वैशिष्ट्यम्। एवं विषयतः विरोधः प्रदर्शितः। यः विषयः अविद्यया भासते, अविद्यया किं भासते? द्वैतं भासते। तद्विरोधी भवति विद्यायाः विषयः। तस्मात् विषयतः विद्यायाः अविद्यया विरोधो वर्तते इत्यभिप्रायः। किंच व्याख्यानं किंच विद्या स्वजन्मनि एव अविद्यामपेक्षते। विद्या स्वोत्पत्तौ एव अविद्यामपेक्षते, न तु फले। कर्म पुनः स्वोत्पत्तौ फले च
अविद्यामपेक्षते इति वैलक्षण्यान्तरम् आह। एवम् अन्यद्वैलक्षण्यमुच्यते। मूले स्वात्मोत्पत्तौ एव शास्त्राद्यपेक्षते। विद्या अथवा आत्मज्ञानं स्वात्मोत्पत्तौ एव शास्त्रादिद्वैतम् अपेक्षते। कर्म पुनः स्वात्मोत्पत्तौ उत्पन्नञ्च। व्याख्यानं क्रिया चेत् फलसाधनं विद्यावत् स्वक्षणे एव तत् किं न साधयेत् इत्याशङ्क्य। यदि कश्चन एवं पृच्छति क्रिया फलसाधनं भवति चेत् इदानीं विद्या फलं कदा जनयति? विद्या स्वक्षणे एव फलं जनयति। इत्युक्ते यदा विद्या उदेति तदा एव तस्य फलमपि प्राप्यते। तत्र कालव्यवधानं नास्ति। उत्पन्नायामेव विद्यायां तत्फलम् अपि प्राप्यते। तत्र कालव्यवधानं किमपि नास्ति। किन्तु कर्मसु तथा न भवति। कर्म उत्पत्तिमात्रेण फलं न जनयति। उत्पत्तिक्षणे एव फलं न जनयति। तत्र विलम्बो वर्तते, कालव्यवधानं भवति। तत्र कश्चन एवं पृच्छति क्रिया चेत् फलसाधनं। यदि क्रिया फलसाधनं भवति तर्हि विद्यावत् स्वक्षणे एव तत् किं न साधयेत्? स्वक्षणे एव इत्युक्ते स्वोत्पत्तिक्षणे एव फलमपि कुतो न साधयेत्? स्वक्षणे इत्युक्ते उत्पन्नमात्रे एव। उत्पन्नमात्रमेव कर्म फलं कुतो न जनयति इति प्रश्नः इत्याशङ्क्य। तस्य उत्तरं स्वर्गादिफलस्य तदनुपलम्भात्। स्वर्गादिफलं कर्मकाले एव न प्राप्तुं शक्यते। इदानीं यः कर्म करोति सः इदानीमेव स्वर्गं प्राप्नोति चेत् क्लेशो भवति। सः कर्म कुतः कस्मै प्रयोजनाय सः कर्म करोति? एतज्जन्म परिसमाप्य तदनन्तरं स्वर्गं प्राप्स्यामि। एतस्मात् जन्मनः ऊर्ध्वं स्वर्गं प्राप्स्यामि इति मत्वा सः स्वर्गप्राप्तिसाधनभूतं कर्म किञ्चित् अनुतिष्ठति। यदि इदानीमेव यदा कर्म कुर्वन् अस्ति तदा एव तेन स्वर्गः प्राप्यते चेत् क्लेशो भविष्यति। प्रायः एवं सति जनाः स्वर्गार्थं कर्म न कुर्युः। तस्मात् स्वर्गादिफलस्य तदनुपलम्भात् यः कर्म करोति तत्क्षणे एव स्वर्गं प्राप्नुवन् कोऽपि न दृष्टः। अपि च क्रियायाश्च अदृष्टद्वारेण फलसाधनत्वात्। क्रिया साक्षात् फलसाधनं न भवति, अदृष्टद्वारेण फलसाधनं भवति। इत्युक्ते या क्रिया इदानीं क्रियते सा आदौ अदृष्टं किञ्चित् जनयति। अदृष्टं पुण्यपापरूपं किञ्चित् जनयति। तत् कालान्तरे फलं ददाति। तस्मात् क्रिया अदृष्टद्वारेण कालान्तरे फलं प्रददाति।
अपि च स्वातन्त्र्याभावाच्च क्रियायाः स्वातन्त्र्यं नास्ति। इत्युक्ते अदृष्टद्वारेण एव क्रियाफलं ददाति, तस्मात् क्रियायाः फलदाने स्वातन्त्र्यं नास्ति। साक्षादेव क्रियाफलदाने समर्था नास्ति। तस्मात् मयिवम् एवं नास्ति। क्रिया स्वकाले एव फलं न जनयति इत्यभिप्रेत्य आह। नहि इति नहि क्रिया कारकनिस्पृहा कल्पकोटिव्यवहितफलदानाय स्वात्मानं बिभर्ति। साध्यमानमात्ररूपत्वात् तस्याः या क्रिया वर्तते सा कारकनिस्पृहा स्वात्मानं न बिभर्ति। सा कारकनिस्पृहा इत्युक्ते कारकनिरपेक्षा सती फलदानाय न प्रभवति। फलदानाय वस्तुतः स्थितौ अपि क्रियाकारकाणि अपेक्षते। स्वात्मलाभार्थं क्रियाकारकाण्यपेक्षते, अपि च फलदानाय अपि कारकाण्यपेक्षते। कल्पकोटिव्यवहितफलदानाय क्रियायाः फलं कदाचित् कल्पकोटिव्यवहितं स्यात्। तदेवोच्यते नाभुक्तं क्षीयते कर्म कल्पकोटिशतैरपि इति। यत्कर्म इदानीं क्रियते तस्य फलम् अस्माभिः कदा प्राप्यते इत्येतद् वक्तुं न शक्यते। कदाचित् अस्मिन्नेव जन्मनि तस्य फलं स्यात्, कदाचित् अग्रिमे जन्मनि स्यात्, भाविनि जन्मनि स्यात्, कदाचित् कल्पकोटिशतैः कल्पकोटिशतव्यवहिते जन्मनि कदाचित् तस्य फलम् अस्माभिर्भुज्येत। एवं इदानीमेव कर्मफलं न जनयति, भाविनि कदाचित् काले फलं जनयति। तस्मात् तादृशं कर्म फलदानाय कारकादीनि अपेक्षते। कारकादीनि अनपेक्ष्य फलदाने तादृशं कर्म समर्थं न भवति इत्यभिप्रायः। व्याख्यानं तत्र मूले एव साध्यमानमात्ररूपत्वात् तस्याः क्रियायाः साध्यमानमात्ररूपत्वात्। साध्यमानमात्ररूपत्वात् इत्युक्ते परतन्त्रत्वात् इत्यभिप्रायः। क्रिया सर्वदा कारकादिपरतन्त्रा भवति, कारकपरतन्त्रा भवति। उत्पत्तौ अपि फलप्रदाने अपि कारकपरतन्त्रा भवति क्रिया। व्याख्यानम् अनुभवविरुद्धं च अनन्तरफलत्वं क्रियायाः इत्याह। अपि च क्रियायाः अनन्तरफलत्वम् इत्युक्ते स्वकाले एव फलप्रदत्वं क्रियायाः अनुभवविरुद्धं च भवति इत्याह। न च इति न च क्रिया मूले न च क्रिया आत्मज्ञानवत् स्वात्मप्रतिलम्भकाले एव स्वर्गादिफलेन कर्तारं संबध्नाति। क्रिया आत्मज्ञानवत्, आत्मज्ञानवत् इति व्यतिरेकदृष्टान्तः। वस्तुतः आत्मज्ञानं स्वात्मप्रतिलम्भकाले एव
स्व उत्पत्तिकाले एव फलं प्रददाति, किन्तु क्रिया तथा न भवति। स्वात्मप्रतिलम्भकाले इति स्वोत्पत्तिकाले स्वर्गादिफलेन कर्तारं न संबध्नाति, तस्मिन्नेव काले क्रिया स्वकर्तारं स्वर्गादिफलेन न संबध्नाति, स्वर्गादिफलं न प्रापयति इत्येतत् अनुभवः अस्माभिस्तथा अनुभूयते। इदानीं यत् कर्म क्रियते तस्य फलम् इदानीमेव अस्माभिर्न दृश्यते, नानुभूयते। व्याख्यानम् आत्मज्ञानम् अपि कर्मापेक्षया अभ्यासद्वारेण वा कैवल्यं साधयतीति मतान्तरम् आशङ्क्य आह। इदानीं कर्मणः विद्यायाः एकं वैलक्षण्यम् उक्तं भवति। तत् किं? कर्म फलप्रदाने कारकान्तरम् अपेक्षते, अविद्यामपेक्षते। कर्मणः फलदाने स्वातन्त्र्यं नास्ति, किन्तु विद्यायाः फलदाने स्वातन्त्र्यं वर्तते इति एकं वैलक्षण्यम् उक्तं भवति। तत्र पूर्वपक्षी चोदयति, आत्मज्ञानमपि कर्मापेक्षया अभ्यासद्वारेण वा कैवल्यं साधयति। पूर्वपक्षी मन्यते यथा कर्म फलप्रदाने स्वतन्त्रं नास्ति, तथैव आत्मज्ञानम् अपि फलप्रदाने स्वतन्त्रं न भवति। आत्मज्ञानमपि फलप्रदाने किञ्चित् सहकारी साधनम् अपेक्षते। तत् किम् इत्युक्ते कर्मापेक्षया कदाचित् कस्यचित् अयं पक्षः आत्मज्ञानं फलप्रदाने कर्म अपेक्षते इति। एवं समुच्चयवादिनः मतं भवति। आत्मज्ञानं केवलं मोक्षफलदाने समर्थं न भवति, तत् कर्म अपि अपेक्षते। ज्ञानिना अपि ज्ञानादूर्ध्वं कर्म अनुष्ठातव्यम्। इति केषाञ्चिन्मतम्। अपि च कस्यचिदन्यस्य एवं मतं वर्तते, अभ्यासद्वारेण आदौ ज्ञानं प्राप्तव्यम्, ततः परं तस्य अभ्यासः करणीयः, ध्यानादिकम् अभ्यसनीयम्। तदा आदौ ज्ञानं, ततः परं ज्ञानाभ्यासः कैवल्यरूपं फलं प्रददाति इति अन्यद्मतम्। अभ्यासद्वारेण वा कैवल्यं साधयति इति मतान्तरम्। एवं मतद्वयं वर्तते। एकं मतम् आत्मज्ञानं कर्मद्वारा कर्म समुच्चितं सत् मोक्षफलं प्रददाति इति। अन्यत् मतं वर्तते आत्मज्ञानम् अभ्यासद्वारा मोक्षं जनयति इति। एतद्द्वयमपि मतं न साधु इत्येतदुच्यते। आत्मज्ञानं पुनरिति मूले आत्मज्ञानं पुनः
पुरुषार्थसिद्धौ न उत्पद्यमानस्वरूपव्यतिरेकेन अन्यद्रूपान्तरं साधनान्तरं वा अपेक्षते। आत्मज्ञानं पुनः पुनः इति वैलक्षण्ये। आत्मज्ञानं पुरुषार्थसिद्धौ इत्युक्ते फलसिद्धौ मोक्षरूपफलसिद्धौ न उत्पद्यमानस्वरूपव्यतिरेकेन। आत्मज्ञानम् उत्पद्यमानस्वरूपमात्रम् अपेक्षते। स्वरूपव्यतिरेकेन अन्यत् किञ्चित् नापेक्षते। अन्यत् किञ्चित् रूपान्तरं न अपेक्षते। तत् कीदृशं रूपान्तरम्? अत्र रूपान्तरम् इत्यनेन किं विवक्षितम् इत्येतद्व्याख्याने उच्यते। रूपान्तरशब्देन अभ्यासः उच्यते। ज्ञानाभ्यासः रूपान्तरशब्देन अभिप्रेतः। वस्तुतः अस्माभिरपि ज्ञानाभ्यासः उच्यते। ज्ञानाभ्यासः इत्युक्ते निदिध्यासनं। किन्तु निदिध्यासनं किं प्रयोजनम् इति चेत्, निदिध्यासनं ज्ञाने यानि प्रतिबन्धकानि सन्ति तेषां निवृत्त्यर्थं भवति निदिध्यासनं। वस्तुतः ज्ञाने यत् प्रतिबन्धकं वर्तते तस्य निवृत्तिः निदिध्यासनेन साध्यते। निदिध्यासनद्वारा दृढम् अपरोक्षज्ञानं प्राप्यते, अप्रतिबद्धं ज्ञानं प्राप्यते। यदा तादृशम् अप्रतिबद्धं ज्ञानं प्राप्यते तदा तत् ज्ञानमेव अज्ञानं निवर्तयति। वस्तुतः अभ्यासः अज्ञानं न निवर्तयति। अज्ञाननिवर्तकं ज्ञानमेव, न तु अभ्यासः। अभ्यासरूपा या क्रिया वर्तते सा ज्ञाने प्रतिबन्धभूतां विपरीतभावनां निवारयति। तावदेव निदिध्यासनस्य प्रयोजनम्। किन्तु अभ्यासः फलप्रदं न भवति, फलजनको न भवति। फलं तु ज्ञानेनैव सिद्ध्यति। एतदवगन्तव्यम्। रूपान्तरशब्देन अभ्यासः उच्यते, साधनान्तरशब्देन च कर्म। साधनान्तरशब्देन कर्म उच्यते। ज्ञानं कर्म न अपेक्षते, अभ्यासम् अपि न अपेक्षते। इदानीं व्याख्यानम्। आत्मज्ञानस्य अपि अनपेक्षत्वम् अयुक्तम्। पूर्वपक्षी पृच्छति, आत्मज्ञानस्य यत् अनपेक्षत्वमुक्तं तदयुक्तम्। आत्मज्ञानं साधनान्तरं न अपेक्षते इति यदुक्तं तदयुक्तं। कुतः? अनादिकालप्रवृत्तद्वैतदर्शनसंस्काराभ्यां बाधपरिहाराय आत्मज्ञानं प्रबलेन द्वैतदर्शनेन तत्संस्कारेण च बाध्यते। यद्यपि आत्मज्ञानम् उत्पन्नं तथापि तत् द्वैतदर्शनेन बाध्यते। कथं बाध्यते इति चेत् द्वैतदर्शनं प्रबलं भवति। कथं प्रबलं तस्य प्राबल्यं कथं भवति इति चेत् अनादिकालप्रवृत्तत्वात्। द्वैतदर्शनम्
अनादिकालप्रवृत्तं तस्मात् तस्य प्राबल्यं वर्तते। ज्ञानं तु इदानीमुत्पन्नं तस्मात् ज्ञानस्य दौर्बल्यं स्यात्। अपि च द्वैतदर्शनस्य संस्कारः अपि आत्मज्ञानं बाधते। तस्मात् एताभ्यां द्वैतदर्शनसंस्काराभ्यां बाधपरिहाराय एताभ्यां ज्ञानस्य यः बाधो भवति तत्परिहारार्थं तस्य अपि अभ्यासादिसापेक्षत्वात् इत्याक्षिप्य तस्मात् आत्मज्ञानम् अपि अभ्यासादि अपेक्षते। अभ्यासादिकम् अपेक्ष्य एव आत्मज्ञानं फलं जनयति इत्याक्षिप्य एवम् आक्षेपः। तस्य समाधानम् उक्तश्लोकेन इत्यस्ति। उत्तरश्लोकेन इति पाठः साधीयात्। उत्तरश्लोकेन समाधत्ते। कुत एतत् इत्यादिना। कुतः एतत् इत्युक्ते आत्मज्ञानं रूपान्तरं साधनान्तरं वा न अपेक्षते इत्येतत् कुतः तदुच्यते। यतः श्लोकः सम्यग्ज्ञानं प्रमाणोत्थं भवति, प्रमाणजनितं भवति। प्रमाणजनितत्वात् सम्यग्ज्ञानं बलवद्भवति। अनादिकालप्रवृत्तद्वैतदर्शनापेक्षया अपि सम्यग्ज्ञानं प्रबलं भवति, बलवत्तरं भवति। कुतः? तस्य प्रमाणोत्थत्वात्। द्वैतदर्शनं प्रमाणोत्थं न भवति, तस्मात् तस्य दौर्बल्यं वर्तते। यत् प्रमाणोत्थं तत् प्रबलं भवति। तस्मात् ईदृशं सम्यग्ज्ञानं न बाध्यते। केन न बाध्यते? व्याख्यानं न बाध्यते। अद्वैतदर्शनं द्वैतदर्शनसंस्काराभ्याम् इति शेषः। अद्वैतदर्शनम् अद्वैतदर्शनरूपं सम्यग्ज्ञानं द्वैतदर्शनेन वा तत्संस्कारेण वा न बाध्यते। व्याख्यानं स्वयंच द्वैतदर्शनसंस्कारयोः बाधनाय अभ्यासादिकम् अपेक्षते इत्यत आह। इदानीम् आशंका। पूर्वपक्षी एवं पृच्छति, स्वयं च आत्मज्ञानं स्वयं द्वैतदर्शनतत्संस्कारयोः बाधनाय अभ्यासादिकम् अपेक्षते इति पूर्वपक्षिणः प्रश्नः, आशंका। अत आह तस्य उत्तरत्वेनोच्यते आकांक्षतेन चाप्यन्यद् बाधनं प्रति साधनम्। आत्मज्ञानं बाधनं प्रति, द्वैतदर्शन बाधनं प्रति अन्यत् साधनं किमपि न आकांक्षते। अभ्यासादिकं वा कर्मादिकं वा साधनं न अपेक्षते, न आकांक्षते। केनचित् साधनेन विना एव आत्मज्ञानम् अविद्यां नाशयति, द्वैतं बाधते।
तस्मात् अविद्यायाः कर्मणः वैलक्षण्यं वर्तते। तस्मात् आत्मज्ञानम् अज्ञाननिवर्तने प्रभवति। अज्ञाननिवृत्तये प्रभवति आत्मज्ञानम्। स्थापयामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।